अभिवादये अहमस्मि गवीषद्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। दावोस इत्यत्र प्रवर्तमाना भारतस्य सशक्ता सहभागिता। अद्य भवेत् तीव्रगत्या वर्धमानायां देशस्य अर्थव्यवस्थायां चर्चा। कृत्रिमबुद्धिमत्तायाम् अर्थव्यवस्थायां च जातायां चर्चायां केन्द्रीयमन्त्री अश्विनी वैष्णवः कृतवान् सहभागिताम्। असौ उक्तवान् भारतम् AI इति कृत्रिमबुद्धिमत्ताक्षेत्रे विश्वे अग्रत्वं भजते। स्पेन् देशस्य विदेशमन्त्री जोस मैनुअल अल्बेरेज इत्यसौ द्विदिवसीयां भारतयात्रां कुर्यात्। राष्ट्रपतिपदासीनां द्रौपदी मुर्मुवर्याम् अथ विदेशमन्त्रिणं डॉक्टर S जयशंकरं सम्मिलेत् असौ। विभिन्नराज्येषु आयोक्ष्यमाणेभ्यः विधानसभानिर्वाचनेभ्यः निकायनिर्वाचनेभ्यः च भाजपादलं कटिबद्धम्। निर्वाचनप्रभारिणः सह प्रभारिणः च नियुक्ताः। वरिष्ठनेतृभ्यः दायित्वानि सूचितं गतानि। पश्चिमबङ्गालराज्ये आशाकार्यकर्तॄणां विरोधप्रदर्शनं तीव्रीभूतम्। अद्य राज्यस्वास्थ्यभवनस्य समक्षं विरोधप्रदर्शनस्य अस्ति योजना। न्यूनतमवेतनपरास्ति अभियाचना। न्यूजीलैंड दलं विरुध्य पञ्चस्पर्धासमन्वितायाः 20-20 क्रिकेट क्रीडाशृङ्खलायाः समारम्भः अद्य प्रभृति। प्रथमा स्पर्धा अद्य नागपुरे जायेत। सूर्यकुमार यादवस्य नेतृत्वे T20 विश्वचषकप्रतियोगितायां प्रथमक्रमे भारतीयदलस्य भवेत् अग्निपरीक्षा। भाजपेति दलस्य राष्ट्रियाध्यक्षरूपेण नितिननवीनस्य नाम्नः औपचारिकी घोषणा समभवत्। एतस्मिन् अवसरे प्रधानमन्त्रिणं नरेन्द्रमोदिनं समेत्य भाजपादलस्य अन्ये वरिष्ठनेतारः समुपस्थिताः आसन्। पञ्चवारं बिहारराज्ये विधायकः असौ नितिननवीनः दलस्य शीर्षपदाय एकमात्रं प्रत्याशी आसीत्, यस्य समर्थनं प्रधानमन्त्रिणं नरेन्द्रमोदिनं समेत्य अन्ये वरिष्ठाः भाजपानेतारः अकुर्वन्। भाजपादलस्य सङ्घटनपर्वणः राष्ट्रीयः निर्वाचनाधिकारी के लक्ष्मणः नितिननवीनवर्यं प्रति निर्वाचनपरं प्रमाणपत्रं समार्पयत्। सङ्घटनपर्वणि एतस्मिन् पूर्वभाजपाध्यक्षाः वर्तमाने च केन्द्रीयमन्त्रिणः JP नड्डा इत्यसौ, अमितशाहः, नितिनगडकरीः, राजनाथसिंहः च उपस्थिताः अभवन्। कार्यक्रमे भाजपाशासितराज्यानां मुख्यमन्त्रिणः, राष्ट्रीयपदाधिकारिणः, राज्यैकांशानाम् अध्यक्षाः, राष्ट्रीयकार्यकारिण्याः सदस्याः चापि उपस्थिताः आसन्। एतस्मिन् अवसरे प्रधानमन्त्रीवर्यः उक्तवान्, अहं भाजपादलस्य कार्यकर्ता अस्मि, एतदर्थं मम गौरवानुभूतिः अस्ति। असौ उक्तवान् यत् भाजपादलं सर्वदा अनुशासनं समाचरति, अतः सङ्घटनपद्धत्या नितिननवीनः मम पालकः अस्ति इति। आज भाजपा का जितना फोकस संगठन के विस्तार पर है, उतनी ही बड़ी प्राथमिकता कार्यकर्ता के निर्माण की भी है। भाजपा एक ऐसी पार्टी है जहां लोगों को लगता होगा कि नरेंद्र मोदी देश के प्रधानमंत्री है, तीसरी बार प्रधानमंत्री बने, 50 साल की छोटी आयु में मुख्यमंत्री बन गए, 25 साल से लगातार हेड ऑफ द गवर्नमेंट रहे हैं। ये सब अपनी जगह पे हैं, लेकिन इन सब से भी बड़ी चीज मेरे जीवन में है, मैं भारतीय जनता पार्टी का कार्यकर्ता हूं। ये सबसे बड़ा गर्व है। और जब बात पार्टी के विषयों को आती है, तब माननीय नितिन नवीन जी, मैं एक कार्यकर्ता हूं, वे मेरे बॉस हैं।
भाजपादलस्य राष्ट्रियाध्यक्षरूपेण घोषणायाः अनन्तरं नितिननवीनः सर्वान् कार्यकर्तॄन् प्रति आभारभावं प्रकटितवान्। स्वकीये प्रथमे एव सम्बोधने नितिननवीनः उक्तवान्, प्रधानमन्त्रिणः मोदिनः नेतृत्वम् अस्मभ्यं सर्वेभ्यः मार्गदर्शकरूपमस्ति। असौ कथितवान् यत् वयं सर्वे सम्भूय विकासप्रारूपम् अग्रे नयेम। सहैव एतस्मिन् अवधौ नितिननवीनः विकसितभारतपरं सङ्कल्पमपि सविशेषं स्मृतवान्। तत्रैव असौ आगामिनीं नैर्वाचनिकयोजनाम् अपि विवृतवान्। असौ अकथयत् यत् 5 राज्येषु आगामिनिर्वाचनेषु सर्वाणि अपि समाह्वानानि अतिक्राम्य अस्माभिः विजयः प्राप्तव्यः इति। अगले कुछ महीने में तमिलनाडु, असम, बंगाल, केरल और पुडुचेरी में चुनाव होने जा रहा है और वहां की डेमोग्राफी की पूरी चर्चा हो रही है। किस प्रकार से बदले हुए डेमोग्राफी में वहां चीजें बदल रही हैं और हमारे लिए अपने आप में एक चुनौती है, लेकिन हम पूरी तरह से आश्वस्त हैं कि भाजपा का कार्यकर्ता अपने संघर्ष और परिश्रम के बल पर इन 5 राज्यों में सशक्त भाजपा का नेतृत्व प्रदान करने जाएगा। और हम हमेशा विश्वास करते हैं कि हमें अपनी आस्थाओं के केंद्र के लिए और सनातन परंपराओं को केंद्र को बचाने की लड़ाई अगर लड़नी है तो निश्चित रूप से अपने देश को सुरक्षित रखने की लड़ाई लड़नी है तो इन 5 राज्यों में हमें एक मजबूत ताकत बन के आना है। पश्चिमबङ्गालराज्ये आगामि विधानसभा निर्वाचनमालक्ष्य बिहारराज्यस्य प्राक्तनः उपमुख्यमन्त्री भाजपादलीयः च वरिष्ठनेता ताराकिशोरप्रसादः सविशेषम् उक्तवान् यत् पश्चिमबङ्गालराज्ये एतस्मिन् पर्याये भाजपादलं विजयश्रियं नूनम् अवाप्नुयात्, यत् राज्ये भाजपादलीयः ध्वजः समग्रे राज्ये उत्तोलितः भवेत् इति। बंगाल कहीं न कहीं जल रहा है और भारतीय जनता पार्टी ने जो संकल्प लिया है कि पश्चिम बंगाल में जो एक तानाशाही सरकार है उसका खात्मा हो, बंगाल में एक ऐसी सरकार आवे जो बंगाल के विकास के लिए केंद्र की योजनाएं कैसे आम आदमी तक पहुंचे, इसकी एक सोच रखे, इसकी एक इस दिशा पर पश्चिम बंगाल में भारतीय जनता पार्टी एवं एनडीए की सरकार बने। अनेकेषु राज्येषु विधानसभा निर्वाचनम् अथ स्थायी निकाय निर्वाचनम् आलक्ष्य भाजपादलेन अनेकेभ्यः वरिष्ठनेतृभ्यः नैर्वाचनिकप्रभारः समुद्घुष्टः। एतस्मिन् क्रमे विनोद तावडे इत्यसौ केरल विधानसभा निर्वाचनेन सह चण्डीगढ़ मेयर इत्येतत् निर्वाचनमपि निरीक्षेत। तत्रैव तेलंगाना म्युनिसिपल कॉर्पोरेशन इत्येतस्य निर्वाचनाय महाराष्ट्र प्रशासने मन्त्री आशीष शेलार इत्यसौ प्रभारीरूपेण नियुक्तः अस्ति। ग्रेटर बेंगलुरु कॉर्पोरेशन इलेक्शन इत्येतदर्थं च पूर्वमहासचिवः राममाधवः नैर्वाचनिकप्रभारीरूपेण भाजपादलेन नियुक्तः इति विशेषः। स्पेन देशस्य विदेशमन्त्री जोस मैनुअल अल्वेरेज इत्यसौ 2 दिवसीयां भारतयात्रां कुर्यात्। यात्रावधौ असौ राष्ट्रपतिपदासीनां द्रौपदी मुर्मुवर्यां, विदेशमन्त्रिणं डॉ एस जयशंकरं च सम्मिलेत्। विदेशमन्त्री जोस मैनुअल अल्वेरेज इत्यस्य एषा भारतयात्रा विविधदृशा महत्त्वपूर्णा कथ्यमाना अस्ति। एतस्याः यात्रायाः अवधौ उभयोः पक्षयोः मिथः आतङ्कवादस्य विरोधे वैश्विकयुद्धस्थितौ अनेकेषु च क्षेत्रीयेषु वैश्विकेषु प्रकरणेषु विचारविनिमयः भवेत् इति सूच्यमानमस्ति। पश्चिमबङ्गालराज्ये गहन पुनरीक्षण प्रक्रिया सम्बद्धानां केन्द्राणां सुरक्षाव्यवस्थाः समाश्रित्य राज्यस्य मुख्यनिर्वाचनकार्यालयेन कठोरादेशाः प्रदत्ताः। अवधातव्यमस्ति यत् सर्वोच्चन्यायालयेन गहन पुनरीक्षण प्रक्रियायाः अन्तर्गतं लोकश्रवणकेन्द्रेषु विधिव्यवस्थाः सुनिश्चेतुं महानिदेशकाय अथ जनपदाधिकारिभ्यः निर्देशाः प्रदत्ताः। परञ्च प्रदत्तनिर्देशानाम् अनन्तरमपि दक्षिण 24 परगना इत्येतस्य स्थलस्य बासन्ती सन्देशखाली ब्लॉक 1 इत्यनयोः क्षेत्रयोः अतिमात्रायां हिंस्रघटनाः संघर्षाः समुत्पन्नाः। तावत् निर्वाचनायोगेन तत्रत्यं प्रशासनं प्रति प्रश्नचिह्नं समङ्कितमस्ति। पश्चिमबङ्गालराज्ये आशाकार्यकर्तॄणां न्यूनतमवेतनातिरिक्तं वृद्धिगतम् अभ्यर्थनमाश्रित्य विरोधप्रदर्शनं जायमानमस्ति। आशाकार्यकर्त्र्यः अधुना स्वास्थ्यभवनस्य पुरतः विरोधप्रदर्शनस्य आह्वानं कृतवत्यः। यमभिलक्ष्य बङ्गाल आरक्षिदलेन स्वास्थ्यभवनं परितः सुरक्षाव्यवस्थाः दृढाः कृताः। तत्रैव राज्यस्य विभिन्नजनपदानाम् आशाकार्यकर्त्र्यः विरोधस्य
अवरोधनार्थम् अथ निगडनस्य आरोपान् अपि ख्यापितवत्यः इति। केन्द्रीय मंत्री अश्विनी वैष्णवः दावोस इत्यत्र विश्वार्थिकमञ्चपरे उपवेशने कृत्रिमबुद्धिमत्तायाम् अर्थव्यवस्थायां च आलक्ष्य जातायां चर्चायां सहभागितां कृतवान्। केन्द्रीय मंत्री अश्विनी वैष्णवः तत्र उक्तवान् यत् भारतम् AI इति कृत्रिमबुद्धिमत्ता क्षेत्रे विश्वे अग्रणी अस्ति, अथ विश्वस्य भूराजनीतौ भारतस्य स्वकमेकं प्रारूपम् अस्ति इति। स्विट्जरलैंड देशस्य दावोस नगरे विश्वार्थिकमञ्चस्य वार्षिकसम्मेलनं जायमानमस्ति। अद्य अस्य सम्मेलनस्य तृतीयं दिनं भवेत्, यत्र किं भारतं विश्वस्य तृतीयम् अर्थव्यवस्थायुतं राष्ट्रं भवेत् इत्येतस्मिन् विषये महत्त्वपूर्णं चर्चासत्रम् आयोज्येत। तावतेतस्मिन् चर्चासत्रे विश्वस्य अथ भारतीयार्थव्यवस्थायाः विशेषज्ञाः अथ उद्योगजगतः नेतारः अपि सहभागितां कुर्युः इति। उपराष्ट्रपतिः CP राधाकृष्णन् वर्यः गतदिने नवदिल्ल्याः ढाका इत्याख्ये क्षेत्रस्थिते गान्धी आश्रमे हरिजनसेवकसङ्घस्य भ्रमणं कृतवान्। तत्र हि असौ महादेव देसाई पुस्तकालयस्य विस्तारस्य उद्घाटनं कृत्वा प्रोफेसर डॉ शंकर कुमार सान्याल द्वारा लिखितस्य पुस्तकस्य ज्ञानोदययुग महात्मा गांधी का दृष्टिकोण इत्यभिनामधेयकस्य विमोचनमपि कृतवान्। एतस्मिन् अवसरे उपराष्ट्रपतिवर्यः अभिव्यक्तवान् यत् पुस्तकालयाः सामाजिकपरिवर्तनस्य साधनभूताः भवन्ति, अथ ज्ञानचरित्रविवेकसामाजिकोत्तरदायित्वानां निर्माणं कुर्वन्ति इति। गायत्री तीर्थ शान्तिकुञ्ज इत्येतस्य शतवर्षपूर्तिसमारोहस्य तृतीये दिने भव्यायाः कलशयात्रायाः आयोजनम् अभवत्। एतस्यां कलशयात्रायां शान्तिकुञ्जसम्बद्धैः देशविदेशेभ्यः समागतैः सहस्राधिकैः अनुसरणकर्तृभिः सोत्साहं भागग्रहणं कृतम्। यात्रा एषा शान्तिकुञ्जे प्रज्वलितायाः अखण्डज्योतेः प्रारभ्य विभिन्नानि धार्मिकस्थलानि, आस्थाकेन्द्राणि तथा च शान्तिकुञ्जेन सम्बद्धानि 5,000 केन्द्राणि यावत् गत्वा हरिद्वारं प्राप्नोत्। अत्यन्तम् उत्साहेन एतस्याः यात्रायाः स्वागतम् अभवत्। एतस्याः कलशयात्रायाः मुख्यमुद्देश्यम् आचार्य श्रीरामशर्मणः युगनिर्माणपरस्य सन्देशस्य देशविदेशेषु प्रसारणमासीत् इति। अद्य प्रभृति न्यूजीलैंड दलं विरुध्य पञ्चस्पर्धासमन्वितायाः 20-20 क्रिकेट क्रीडाशृङ्खलायाः समारम्भः जायेत। प्रथमा हि स्पर्धा एषा अद्य नागपुरे भवेत्। तावत् सूर्यकुमार यादवस्य नेतृत्वे T20 विश्वचषकप्रतियोगितायाम् एतस्मिन् प्रथमे क्रमे भारतीयं दलम् अग्निपरीक्षां प्रदद्यात् इति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्। महीने का